भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालं कालाय रुद्राय नीलजीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रचर्माम्बरा पशूनां पतये सुव्यं घोरीकान्ताय मङ्गलम् भस्मोदूलितदेहाय कालयज्ञोपवीतिनि रुद्राक्षमालाभूषाय ॐ यकेशाय सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिनी सच्चिदानन्दरूपाय प्रमदेशाय मङ्गलम् मृत्युञ्जयाय शम्भाय सृष्टिस्थित्यन्तका ्रम्बकाय शान्ताय त्रिलोकेशाय मङ्गलम् गङ्गाधराय सोमाय नमो हरिहराग्मनी उग्राय त्रिपुरज्ञाय वा सजोजाताय शर्वाय भव्यज्ञानप्रदायिनि ईशानाय नमः पञ्चवत्राय सदा शिवस्वरूपाय न मत्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम् श्रीचामुण्डाप्रेरितेन रचितं मङ्गलाष्टकं तस्याभीष्टप्रदं शम्भो शिवम् मङ्गला